वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मित्राणि, सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे इदमस्ति नवमं सत्रम्। पूर्वतने सत्रे वयं सरोवरशब्दविषये निर्णयं कृतवन्तः। अन्ते सरोवरशब्दः पुल्लिङ्गे एव इति। तदनन्तरम् अस्ति शुद्धिकौमुदी पुस्तके 34तमे पृष्ठे अधः अस्ति मल्लिकागोपालशब्दः पुंसि एव लिखित्वा अनन्तरं प्रश्नचिह्नं कृतमस्ति। पुंसि एव किम् इति प्रश्नः। अनन्तरं वाक्यम् एवं लिखितमस्ति, आधुनिके काले महिलानां नामानि श्रूयन्ते। मल्लिका गोपाल, सरस्वती दिवाकर, वंदना नागराज, मयापि बहुत्र अनुभूतम्, उषा नटराज, सावित्री प्रताप, एवं बहूनि नामानि अस्माभिः श्रूयन्ते। लिखति अत्र मल्लिका सरस्वती वंदनादीनि महिलानां नामानि। ताः आधुनिकं व्यवहारम् अनुसरन्त्यः स्वनाम्ना पत्युः नाम अपि योजयन्ति। मल्लिका इति पत्न्याः नाम, गोपालः इति पत्युः नाम, तदपि योजयित्वा एव कथयन्ति। ततः मल्लिका गोपाल, सरस्वती दिवाकर, वंदना नागराज प्रभृतीनि नामानि सिद्ध्यन्ति। एतानि अखण्डपदानि प्रकृतिप्रत्ययरहितानि च इति चिन्तनीयं भवति प्रायः। अत्र अभ्यासं कुर्वन्तः बहवः नूतनाः इति कारणतः किञ्चित् स्पष्टं करोमि। सर्वस्यापि शब्दस्य मूलं किम्? प्रकृतिः का, प्रत्ययः कः इति चिन्तनं क्रियते। प्रकृतिः प्रातिपदिकं भवितुमर्हति अथवा धातुः अपि प्रकृतिः भवितुमर्हति। अनन्तरं प्रत्ययः आगच्छति। प्रकृतिप्रत्यययोः मेलनेन व्यवहारार्थं योग्यं रूपं सिद्धं भवति। एतेषु शब्देषु प्रकृतिप्रत्ययविवेकः शक्यते वा इति प्रश्नः अस्ति। एतानि अखण्डपदानि प्रकृतिप्रत्ययरहितानि च इति चिन्तनीयं भवति प्रायः। तन्मध्ये अत्र एका टिप्पणी अपि लिखिता अस्ति, पठामि। मल्लिका गोपाल इत्यादिषु मल्लिका इति एतावता एव अलम्। किं मल्लिका गोपाल इत्यस्याः विदेशीय व्यवहारानुकारिण्याः आनुपूर्व्याः अनुसरणेन इति केचन वदेयुः। तादृशस्य व्यवहारस्य औचित्यम् अत्र न चर्च्यते। तदर्थं न एषा भूमिः अपि। यः व्यवहारः दृश्यते तस्य विषये चिन्त्यते अत्र। लोके तु एषः व्यवहारः दृश्यते एव। मल्लिका गोपाल पुनः यानि उदाहरणानि उक्तानि तत्सदृशः व्यवहारः दृश्यते एव। काचित् व्यवस्था चिन्तनीया इति कृत्वा तद्विषये चिन्तनम् आरब्धमस्ति। अग्रे लिखति सः ग्रन्थकारः, अत्र मल्लिका शब्दोऽपि व्युत्पन्नः, गोपाल शब्दोऽपि तादृशः एव। किन्तु
मल्लिका गोपाल इति या आनुपूर्वी दृश्यते तया युक्तं पदं साधयितुम् उपोद्बलकं समासशास्त्रं न किंचन अस्ति। अनयोः पदयोः योग्यं समासं कर्तुं योग्यं शास्त्रं किमपि नास्ति। वयं वदेम मल्लिकया सहितः गोपालः मल्लिका गोपालः इति वदामः, वक्तुं शक्यते, किन्तु तेन अपेक्षितः अर्थः न सिद्ध्यति। यः अर्थः अपेक्षितः तमेव अर्थं बोधयितुं तथा समासं कर्तुम् अपेक्षितं शास्त्रं सूत्रं किमपि नास्ति। अतः तत्पदस्य प्रकृतिप्रत्ययरहितत्वं चिन्तनीयं स्यात्। एतत् पदं यदस्ति प्रकृतिप्रत्ययरहितम् इति चिन्तनं करणीयं भवेत्। तथैव एकव्यक्तिबोधकं तत् पदम् अखण्डमेव स्यात्। मल्लिका गोपालः इति वदामः, तत्र नामद्वयमस्ति, मल्लिका अपि अस्ति गोपालः अपि अस्ति, किन्तु सः शब्दः बोधयति मल्लिकां केवलम्। अतः एकव्यक्तिबोधकं तत्पदम् अखण्डमेव स्यात्। तो लेखनावसरे द्वयोः पदयोः मध्ये स्थलावकाशदानात् सखण्डता इति भ्रमः मास्तु। लिखितं रूपं पश्यामः चेत् मल्लिका किञ्चित् स्थलं परित्यक्तमस्ति, अनन्तरं गोपालः, तथैव सरस्वती दिवाकरः, मध्ये स्थलं कल्पितमस्ति खलु, अतः सखण्डं पदं भवतु खलु इति भ्रमः भवति चेत् अत एव लिखति, तथा भ्रमः मास्तु। वैषद्यदर्शनाय स्थलावकाशः दर्शितः स्यात्, तावता अखण्डता तु न अपगच्छति। अतः तत् पूर्णं पदम् अखण्डं पदमेव। एवं मल्लिका गोपाल इति पदं सिद्धम्। इदानीं प्रश्नः उदेति, एतस्य पदस्य किं लिङ्गम् इति। वाच्या व्यक्तिः तु स्त्री। मल्लिका गोपाल किमपि उक्तवती इत्युक्ते मल्लिका गोपाल शब्देन या वाच्या अस्ति सा तु स्त्री अस्ति। अतः स्त्रीत्वं मनसि निधाय किं मल्लिका गोपाला इति आकारान्ततां कुर्याम, उत गोपाल शब्दगतस्य पुंस्त्वं मनसि निधाय मल्लिका गोपालः इति वदेम। पुंस्त्वे कृते स्त्रियाः बोधः कथं भवेत् इति प्रश्नः उत्पन्नः भवति। स्त्रीत्वे कृते अन्तिमपदगतं पुंस्त्वं बाधते। गोपालः इति पुल्लिङ्गप्रयोगः अस्ति, स्त्रीत्वे कृते अग्रिमपदगतं पुंस्त्वं बाधते। पुंस्त्वे कृते तद्वाच्यव्यक्तिगतं स्त्रीत्वं बाधते। कथमपि समस्या अस्ति। एतादृशे स्थले का व्यवस्था स्यात् भाषायाः इति प्रश्नः भवति। एषः प्रश्नः अस्मान् सर्वान् नैकवारम् अबाधत। अतः वैयाकरणानाम् उपसर्पणं कृतवन्तः। विशेषतया ग्रन्थकारः ज्येष्ठस्य कस्यचित् वैयाकरणस्य सम्पर्कं कृतवान्। सः लिखति, बेङ्गळूरुनगरे स्थितः, बहुवचनं लिखति सः, बेङ्गळूरुनगरे स्थिताः वैयाकरणवरेण्याः इदानीं दिवङ्गताः सन्ति श्रीमन्तः रङ्गनाथशर्माणः एतस्य उत्तररूपेण अवदन्। किम् अवदन् ते इति चेत् पुंस्त्वमेव युक्तम् इति। कथम् इति पृष्टाः ते, पुनः अवदन्। लिङ्गव्यवस्था शब्दस्य भवति, न तु अर्थस्य। अर्थः यः कोऽपि भवतु, लिङ्गव्यवस्था शब्दम् अनुसृत्य क्रियते। शब्देन वाच्यस्य अर्थस्य यत्किञ्चित् लिङ्गं स्यात् नाम, शब्दगतं तु लिङ्गं
व्याकरणादिविधिम् अनुसरति। गोपाल शब्दः पुंसि, अतः मल्लिका गोपाल शब्दोपि पुंसि एव स्यात्। तत्पदवाच्या व्यक्तिः स्त्री चेदपि न कापि आपत्तिः। व्यक्ति मित्रादीनि पदानि एव अत्र उदाहरणम्। पूर्वम् अस्माभिः पठितमेव, रमेशः मम मित्रम्। मित्रम् इति नपुंसकलिङ्गस्य प्रयोगः कृतः अस्ति, किन्तु रमेशः अस्ति, पुमान् अस्ति, न कापि आपत्तिः। एवमेव अत्रापि मल्लिका गोपालः इति पुल्लिङ्गशब्दः इति उक्तं चेदपि मल्लिकायाः स्त्रीत्वस्य न कापि आपत्तिः इति तेषां समाधानम् एतदासीत्। अतः मल्लिका गोपाल सरस्वती दिवाकरादीनां शब्दानां पुंस्त्वं युक्तिसहं भवति। एतदेव युक्तिम् अङ्गीकरोति, एतद् युक्तिसहं भवति इति ग्रन्थकारः लिखति। अन्ते अन्यदपि वाक्यं लिखति, अथवा मल्लिका गोपाल इत्येतत् अव्युत्पन्नं संज्ञापदम् इति अङ्गीकृत्य तस्य स्त्रीत्वविवक्षां मनसि निधाय आकारान्तता अपि अङ्गीकर्तुं शक्या इति अपरस्य वैयाकरणविदुषः मतम्। तदा तो मल्लिका गोपाला इत्यपि रूपम्। अन्ततो गत्वा किम् उक्तम् अभवत् इति चेत् पुल्लिङ्गप्रयोगः एव प्रशस्तः। मल्लिका गोपाला इति कदाचित् प्रयोगः कृतः चेदपि साधयितुं शक्यते इति। प्रश्नः भवति, मल्लिका गोपालः उक्तवान् इति वक्तव्यं वा उक्तवती इति वा? पुनः स्पष्टतां करोमि, वयं तु स्त्रियमेव वक्तुम् इच्छामः। अतः मल्लिका गोपालः उक्तवती इति प्रयोगं कुर्मः, चिन्ता नास्ति। किमर्थमिति चेत् मल्लिका गोपाल शब्देन वाच्या तु स्त्री अस्ति, अतः मल्लिका गोपाल उक्तवती इति प्रयोगः न दोषाय। वयं तु इतोपि सरलं मार्गम् आश्रयामहे, तेन सह महोदय शब्दस्य प्रयोगं कुर्मः। मल्लिका गोपाल महोदया इति वदामः, तदा तु अस्माकं क्लेशः एव न भवति, तस्य मार्गस्य अनुसरणमपि कर्तुं शक्यते एव। अग्रे अस्ति भारती सरस्वत्यादीनां पदानां किं लिङ्गम्। भारती शब्दः अस्ति, अस्माकं माता अस्ति भारती, तथैव गीर्वाग्वाणी सरस्वती, तस्मिन्नर्थेपि भाषा तु भारती, अत्र भारती शब्दः अस्ति। सरस्वती शब्दस्तु प्रसिद्धः एव, किन्तु ते शब्दाः न, भारती सरस्वती इत्यादयः शब्दाः ये च मठाधिपतीन् निर्देष्टुं प्रयुज्यन्ते। वाक्यं लिखितमस्ति, लोके ये मठाधिपतयः भवन्ति तेषां नामानि भारती सरस्वती इत्येवमादिरूपेण श्रूयन्ते। चन्द्रशेखर भारती इति स्वामिनां नाम, विधुशेखर भारती इति नाम अस्ति। एवमेव सरस्वती, जयेन्द्र सरस्वती, विजयेन्द्र सरस्वती एवं नामानि श्रूयन्ते। एतादृशानां भारती सरस्वत्यन्तादीनां पदानां किं लिङ्गं स्यात्? सामान्यतः भारती सरस्वती इत्यादयः शब्दाः स्त्रीलिङ्गाः शब्दाः, किन्तु स्वामिनां निर्देशं कर्तुं तेषां प्रयोगं कुर्मः चेत् का व्यवस्था इति प्रश्नः भवति। भारती सरस्वती इत्यादयः शब्दाः
स्वामिनां निर्देशार्थं प्रयुज्यन्ते। वस्तुतः अस्माकं देशे दशनामी संप्रदायः इति वदन्ति स्म। तत्र सर्वेपि सन्न्यासाश्रमिणः एतेषु दशसु यत्किमपि एकं नाम स्वीकुर्वन्ति। यथा तीर्थाश्रमवनारण्य गिरिपर्वतसागराः सरस्वती भारती च पुरी नामानि वै दश इति। तीर्थ, आश्रम, वन, अरण्य, गिरि, पर्वत, सागर, सरस्वती, भारती, पुरी एतेषु दशसु नामसु यत्किञ्चिदेकम् अन्ते भवति मठाधीशानां नाम्नाम् अन्ते। एषः सम्प्रदायः। तत्र विशेषतया भारती सरस्वती इति शब्दयोः विषये जिज्ञासा प्रवर्तते। वाच्यस्य अर्थस्य पुंस्त्वं तु स्फुटमेव। अयं मठाधिपतिः इति चन्द्रशेखर भारती इति किमपि प्रयुज्यते। अत्र वाच्यस्य अर्थस्य पुंस्त्वं तु स्फुटमेव। शब्दस्य अन्ते श्रूयमाणानां भारती सरस्वत्यादीनां पदानां स्त्रीत्वं लोके प्रसिद्धम्। एवं स्थिते भारत्याद्यन्तानां पदानां किं लिङ्गं स्यात् इति प्रश्नः। पूर्वोक्ता शास्त्रयुक्तिः एव अत्रापि स्मरणीया। पदगतस्य लिङ्गस्यैव प्राधान्यं भवति अत्र। अतः भारती सरस्वत्यन्तानि पदानि ईकारान्त स्त्रीलिङ्गानि एव इति निर्णयः। तत् पदमस्ति चन्द्रशेखर भारती इति यः शब्दः अस्ति, यत् पदमस्ति तद् स्त्रीलिङ्गं पदमेव इति निर्णयः। किन्तु एतस्य प्रयोगे अस्मादृशानां बहु क्लेशः भवति इति चिन्तनीयं नास्ति। किमर्थमिति चेत् तत्र कश्चन सरलः मार्गः अस्ति। ग्रन्थकारः अग्रे लिखति, एतदत्र स्मर्तव्यं यत् लिङ्गविषयकचर्चावसरे भारत्यन्तानि परिगृहीतानि। इदानीं शब्दानां लिङ्गविषये चर्चा क्रियमाणा अस्ति। प्रासङ्गिकतया एते शब्दाः प्राप्ताः इति कारणतः एते अपि अस्माभिः स्वीकृताः अत्र। तानि च नामानि गृहीतसन्न्यासानां मठाधीशानां भवन्ति प्रायः। तेषां निर्देशावसरे तु बहुवचनप्रयोगः एव शिष्टसम्मतः। अतः नाम उक्त्वा मधुसूदन भारती स्वामिनः, चन्द्रशेखर भारती स्वामिनः, जयेन्द्र सरस्वती स्वामिनः, विश्वेशतीर्थ स्वामिनः, अनेन प्रकारेण वयं बहुवचनं प्रयोगं कुर्मः। अतः बहुवचनप्रयोगः एव युज्यते, न तु एकवचनप्रयोगः। अतः तेन शब्देन सह स्वामिनः इति बहुवचनस्य प्रयोगमपि वयं कुर्मः चेत् अस्माकं समस्या परिहृता भवति। भारती इति शब्दः स्त्रीलिङ्गशब्दो वा भवतु, कदाचित् पुल्लिङ्गशब्दो वा भवतु, व्यवहारे अस्माकं कोऽपि क्लेशः नास्ति। अतः एषः सरलः मार्गः अस्ति। शब्दप्रयोगावसरे शब्दगता लिङ्गव्यवस्था एव अनुसरणीया, न तु तद्वाच्यार्थगता लिङ्गव्यवस्था इति तु आहत्य एतस्य कथनस्य सारः। तर्हि अस्माभिः एतावद् गृहीतव्यं, व्यवहारसम्बन्धे यदा कदापि येषां केषाञ्चित् स्वामिपादानां नाम उच्चारणीयं भवति चेत् वयं बहुवचनप्रयोगं कुर्मः। एतद् भारती स्वामिनः अथवा अमुक सरस्वती स्वामिनः इति स्वामिशब्दमपि योजयित्वा बहुवचनेन प्रयोगं कुर्मः चेत् अस्माकं कोऽपि क्लेशः न भविष्यति। अग्रे
एवं शब्दानां लिङ्गविषये चिन्तनं किञ्चित् कृत्वा अनन्तरं वचनविषये चिन्तनं करोति ग्रन्थकारः। वचनम् एकत्वे एकवचनं, द्वित्वे द्विवचनं, बहुत्वे बहुवचनम् इति सामान्यव्यवस्था संस्कृतभाषायां। किन्तु एतस्याः व्यवस्थायाः अपवादाः अपि सन्ति बहवः। व्यावहारिकाः केचन शब्दाः अत्र सङ्गृहीताः सन्ति यत्र एतस्याः व्यवस्थायाः अपवादः अस्ति तादृशम्। प्रथमम् उदाहरणं दर्शितमस्ति प्राणादयः। प्राणाः सः 15 दिनाङ्के प्राणम् अत्यजत्। कश्चन जनः प्राणम् अत्यजत्, वयं प्रयोगं कुर्मः एवं, किन्तु प्राणान् अत्यजत् इति वक्तव्यं। प्राणान् इति बहुवचनस्य प्रयोगः करणीयः। किमर्थम् इति चेत् प्राणशब्दस्य अर्थः कः? असुः अन्यः शब्दः। अतः लिखति असुपर्यायः प्राणशब्दः बहुवचने एव प्रयोक्तव्यः। एवं प्राणपर्यायः असुशब्दोऽपि। प्राणशब्दः असुशब्दः, द्वयोरपि अर्थः समानः। एतौ द्वौ अपि शब्दौ बहुवचने एव प्रयोक्तव्यौ। तथा च अमरः, पुंसि, भूम्नि, असवः प्राणाः। असवः प्राणाः अनयोः शब्दयोः प्रयोगः भूम्नि बहुवचने तथैव पुंसि पुल्लिङ्गे। पंचसु प्राणेषु अन्यतमः प्राणः एकवचनेपि अस्ति, किन्तु पंचप्राणाः प्राणः, अपानः, व्यानः, उदानः, समानः इति पंचप्राणाः इति वयं जानीमः एव। तेषु एकतमः प्राणः यदा उच्यते तदा तु एकवचनं युज्यते एव। अतः पंचसु प्राणेषु अन्यतमः प्राणः एकवचनेपि अस्ति, स च अत्र न उद्दिष्टः। किमर्थमिति चेत् कश्चन जनः यदा म्रियते सः प्राणं न त्यजति। इत्युक्ते पंचसु प्राणेषु अन्यतमं त्यक्त्वा न, तथा न, स प्राणान् एव परित्यजति। तदर्थं तत्र बहुवचनस्यैव प्रयोगः करणीयः। सः जनः प्राणान् अत्यजत् इत्येव शुद्धः प्रयोगः अस्ति। अग्रिमः शब्दः अस्ति प्रजाः। प्रजाः राजानं स्वकष्टं निवेदितवन्तः। वाक्यमस्ति प्रजाः राजानं स्वकष्टं निवेदितवन्तः। निवेदितवत्यः इति वक्तव्यम्। निवेदितवत्यः स्त्रीलिङ्गप्रयोगोऽपि करणीयः। प्रजाशब्दः नित्यस्त्रीलिङ्गः बहुवचनान्तः च। नित्यस्त्रीलिङ्गः तथैव बहुवचनान्तः च प्रजाः इत्येव। प्रजाशब्देन अभिधेयाः तु पुरुषाः अपि। कस्यचित् देशस्य प्रजाः इत्युक्ते तत्र पुरुषाः अपि भवन्ति, स्त्रियः अपि भवन्ति एव। पुरुषाः अपि अभिप्रेताः। तथापि प्रजाशब्दः स्त्रियाम् इत्यतः तत्सम्बद्धं भूतकृदन्तरूपं स्त्रियामेव स्यात्। अतः प्रजाः कष्टं निवेदितवत्यः। भूतकृदन्तं भूतक्तवतु प्रत्ययान्तस्य प्रयोगः प्रजाः कष्टं निवेदितवत्यः इति करणीयम्। पुनः किञ्चित् विवरणमस्ति। प्रजाशब्दः अपत्यार्थकः एकवचनान्तः अस्ति, किन्तु स च अर्थः अत्र न अभिप्रेतः। कस्यचित् सन्ततिः नास्ति चेत् सा भवति
अप्रजा। तत्र तु सन्ततिः इत्यर्थे प्रजा शब्दः अस्ति, किन्तु स च शब्दः एकवचनान्तः। किन्तु प्रजाः इत्यर्थे कस्यचित् देशस्य जनाः सर्वे इत्यर्थे यः शब्दः प्रयुज्यते स च शब्दः नित्यबहुवचनान्तः। अत्रापि कञ्चन सरलं मार्गं स्मारयितुम् इच्छामि। वयं जानीमः प्रजाशब्दः स्त्रीलिङ्गे इति, किन्तु यदा भाषणं भवति, कथनं भवति, तदा अनवधानतया प्रजाः एवम् उक्तवन्तः इति वयं वदेम। एतां समस्यां परिहर्तुं कश्चन सरलः मार्गः अस्ति। वयं तु तस्मिन् अवसरे प्रजाजनाः इति वदामः। प्रजाशब्दं जनशब्देन सह योजयित्वा प्रयुञ्ज्महे। अतः प्रजाजनाः इति भवति, पुल्लिङ्गशब्दः सिद्धः भवति, क्लेशः अपि परिहृतः भवति। दशरथमहाराजा आसीत्, तस्य प्रजाजनाः सर्वेपि उक्तवन्तः रामस्य यौवराज्याभिषेकः भवतु इति। एवं प्रयोगं कर्तुं शक्नुमः। अग्रिमः शब्दः अस्ति अप्सराः। उर्वशी नाम अप्सराः भूलोकम् आगता। अत्र अप्सरशब्दः सकारान्तः। अप्सराः, अप्सरसौ, अप्सरसः इति रूपाणि। सः बहुवचने प्रयोक्तव्यः इति एकं मतं। यदि बहुवचने प्रयोक्तं भवेत् तर्हि किं वाक्यं किं भवेत्? उर्वशी नाम अप्सरसः भूलोकम् आगता इति वक्तव्यं भवेत्। किन्तु तदनुगुणम् अप्सरसः इति प्रयोक्तव्यं स्यात्। किन्तु बहुवचनं न नियतम् एतस्य शब्दस्य इति वदति अमरकारः। तथा हि आपः सुमनसो वर्षा अप्सराः सिकताः समाः एते स्त्रियां बहुत्वे स्युः एकत्वेपि उत्तरत्रयम् इति। एतदनुसारेण अप्सरा सिकता समाः शब्दाः एकवचनप्रयोगमपि अर्हन्ति एव। अतः एतद्विषये अस्माभिः बहु चिन्तनं करणीयं नास्ति। उर्वशी नाम अप्सराः आगता इति प्रयोक्तुं शक्नुमः एव। एकवचनेन प्रयोगः अपि शिष्टसम्मतः एव। सिकताः इति शब्दः अग्रिमः। सिकताः नद्याः सिकतायां बालाः क्रीडन्ति। सिकता शब्दस्य एकवचनम् अत्र प्रयुक्तम्। बहुवचनप्रयोगे तु सिकतासु इति स्यात्। लभेत सिकतासु तैलमपि यत्नतः पीडयन्। तत्र तु सिकतासु इति बहुवचनस्य प्रयोगः अस्ति। सिकता शब्दस्य एकवचनप्रयोगोऽपि अस्ति। शुद्धिकौमुदीकारः एव लिखति। प्रामाण्यं तु पूर्वं दर्शितम्। अतः एकवचनान्तप्रयोगः सिकतायाम् इति, बहुवचनान्तप्रयोगः सिकतासु इति वा भवितुम् अर्हति। अत्र उभयमपि भवितुम् अर्हति एव। भाष्यकारोऽपि एकवचनान्तं प्रयुक्तवान् दृश्यते। भाष्यकारः पतञ्जलिः सोऽपि दर्शितवान् अस्ति। तद्यथा एका च सिकता तैलदाने असमर्था कार्यप्यसमर्था च इति किमपि वाक्यमस्ति। अतः निर्णयः सिकता शब्दोऽपि एकवचने प्रयोक्तुं शक्या, बहुवचनेऽपि प्रयोक्तुं शक्यः शब्दः। अग्रे अस्ति अक्षताः इति। विवाहदिने बान्धवाः अक्षतं विकिरन्ति इति वाक्यम् अस्ति। अक्षतम् इति एकवचनान्तं दुष्यति, दुष्टः प्रयोगः भवति।
अक्षतान्निति बहुवचनं युज्यते। जातौ एकवचनं युज्यते इति पक्षमाश्रित्य जाति एकवचनम् इति किञ्चिदस्ति। आपणं गत्वा तण्डुलान् आनयतु इति न वदति, तण्डुलम् आनयतु इति वदति कश्चन। तण्डुलम् आनयति इत्युक्ते गत्वा एकं तण्डुलकणं न आनयति, सः तण्डुलान् एव आनयति। किन्तु एकवचनस्य प्रयोगः कृतः किल इति प्रश्नं पृच्छति चेत् तत्र उत्तरं तु तत्र जात्येकवचनं, तण्डुलशब्देन तण्डुलजातिः उच्यते इति। एवमेव अत्र अक्षतशब्दविषयेपि जातौ एकवचनं युज्यते इति पक्षम् आश्रित्य अक्षतशब्दस्य एकवचनान्तत्वं यदि उच्यते एतत् न समर्थनार्हम् इति ग्रन्थकारः लिखति। अक्षतशब्दः पुंसि बहुत्वे च नियतः, तथा च अमरः पुंभूमि चाक्षताः इति। पुं नाम पुल्लिङ्गे, तथैव भूम्नि नाम बहुवचने इति अमरकोशे अस्ति। अतः अक्षतानिति बहुवचनान्तप्रयोगः एव साधुः। अतः आगताः बान्धवाः सर्वेपि अक्षतान् विकिरन्ति इति प्रयोगः उचितः। अनन्तरमस्ति दारादयः केचन शब्दाः। अन्ये केचन शब्दाः यद्यपि दैनन्दिनव्यवहारे न आधिक्येन प्रयुज्यन्ते, तथापि तेषां वचनज्ञानात् कदाचित् वा लाभः स्यादेव इति मत्वा अधः केचन शब्दाः सोदाहरणं दीयन्ते इति उक्त्वा ग्रन्थकारः कांश्चित् शब्दान् अत्र दर्शयति। तत्र प्रथमः शब्दः अस्ति दाराः। दशरथस्य दाराः कौसल्या। दाराः इति बहुवचनमस्ति, कौसल्या इति एकवचनमस्ति। दशरथस्य दाराः कौसल्या। स्त्र्यर्थवाची अपि दारशब्दः पुंसि बहुत्वे च। दाराः नाम पत्नी, तथा हि कोशः भार्या जायाथ पुंभूम्नि दाराः इति। कौसल्या दशरथस्य भार्या, कौसल्या दशरथस्य पत्नी, कौसल्या दशरथस्य दाराः बहुवचनशब्देनापि वक्तुं शक्यते। अनन्तरम् अग्रिमः शब्दः अस्ति लाजाः। कन्याः लाजैः वधूवरौ विकिरन्ति। लाजशब्दः पुंसि नित्यबहुवचनान्तः च अस्ति। कोशो यथा लाजाः पुं भूम्नि चाक्षताः इति अमरः। लाजशब्दः अक्षतशब्दः एवं शब्दद्वयमपि पुंसि तथैव बहुवचने। आचारलाजैरिव पौरकन्याः इति कालिदासस्य प्रयोगः अस्ति रघुवंशे। भवतु। अग्रिमः शब्दः अस्ति आपः। जलम् इत्यर्थः आपः। एतत् जलम् इत्यर्थे वाक्यमस्ति इमाः आपः। एतत् जलम् इत्येव अर्थः। वाक्यप्रयोगः अस्ति इमाः आपः। अपशब्दः स्त्रीलिङ्गः नित्यबहुवचनान्तः। अतः वयं यदि शब्दरूपमञ्जरीं पश्यामः, अपशब्दस्य बहुवचनरूपाणि केवलं तत्र दत्तानि भवन्ति। आपः आपः इत्यादि प्रकारेण केवलं बहुवचनं। किमर्थमिति चेत् नित्यबहुवचनान्तः सः शब्दः भवति। तथा हि कोशः आपस्त्री भूम्नि वारुवारि इत्यादि अग्रे अस्ति। अतः आपशब्दः नित्यबहुवचनान्तः। अतः यदि जलम् इत्यर्थे
अपशब्दस्य प्रयोगः क्रियते एतत् जलम् इति यदुच्यते तदेव इमाः आपः अथवा एताः आपः इत्यपि वक्तुं शक्यते किन्तु बहुवचनस्य प्रयोगः न विस्मर्तव्यः। अनन्तरः शब्दः अस्ति सुमनसः। स्त्रियः सुमनसः इच्छन्ति। सुमनः शब्दः पुष्पवाचकः। तत्र देववाचकः सुमनः शब्दोऽपि अस्ति एव। वृन्दारकादैवतानि तत्र सुमनसः अपि सन्ति, देवाः सुमनसः अपि सन्ति एव। पुनः सुमनः शब्दः पुष्पवाचकः अपि अस्ति। सः सकारान्तः स्त्रीलिङ्गः नित्यबहुवचनान्तः। अतः किं वक्तव्यं? स्त्रियः सुमनसम् इच्छन्ति इति एकवचने प्रयोगः न करणीयः। स्त्रियः सुमनसः इच्छन्ति इति बहुवचनप्रयोगः एव करणीयः। तदनन्तरमस्ति वर्षा शब्दः। वर्षाः वाक्यं दर्शितमस्ति। वर्षासु बालाः क्रीडन्ति। वर्षऋतुपर्यायः वर्षा शब्दः स्त्रीलिङ्गः नित्यबहुवचनान्तः च। अतः ऋतूनां नामानि यदा कथ्यन्ते वसन्तः ग्रीष्मः वर्षाः इति वक्तव्यं। नित्यबहुवचनान्तः इत्यस्ति, स्त्रीलिङ्गः नित्यबहुवचनान्तः च। अमरकोशस्य प्रामाण्यं यथा स्त्रियां भूम्नि वर्षाः इति। वर्षाभ्यष्टक इति सूत्रकारवचनमपि अत्र प्रमाणम्। रामायणप्रयोगो यथा वर्षास्विव च सुक्षेत्रे सर्वं सम्पद्यते मयि। किष्किन्धाकाण्डे अस्ति एतद्वचनं। तर्हि वर्षा शब्दः ऋतुवाचकः। वृष्टिशब्दः तु वर्षणार्थकः। इदानीं वृष्टिः इत्यर्थेपि वर्षशब्दः अस्ति, किन्तु वृष्टिशब्दः तु वर्षणात्मकः। वृष्टिपर्यायः वर्षशब्दः यः अस्ति सः पुंसि नपुंसके वा। अतः अद्य वर्षम् अस्ति नपुंसके, अथवा पुंसि चेत् अद्य वर्षः अस्ति पुल्लिङ्गे वा प्रयोक्तुं शक्यते। तथा हि कोशः शब्दार्णवकोशः। अथ वृष्टिर्वर्षमस्त्री केचिदिच्छन्ति वर्षणम् इति। अतः अयं निष्कर्षः भवितुमर्हति। वर्षशब्दस्य ऋतुवाचकत्वे स्त्रीत्वं, बहुत्वे तु पुंस्त्वं नपुंसकत्वं वा। अतः स्मरामः अस्माभिः कथं वाक्यप्रयोगः करणीयः। इदानीं उपरितनं वाक्यमेव स्वीकुर्मः। वर्षासु बालाः क्रीडन्ति। एतदनुसारम् एतस्य वाक्यस्य अर्थः भवति वर्षर्तौ बालाः क्रीडन्ति इति अर्थः सिद्ध्यति। बहुवचने स्त्रीलिङ्गे प्रयोगः ऋतुवाचकस्य इत्यस्ति चेत् एतस्य वाक्यस्य अर्थः सिद्ध्यति बालाः वर्षर्तौ क्रीडन्ति इति। यदि अस्माकम् अपेक्षा तथा नास्ति, बालाः वर्षे क्रीडन्ति वृष्टौ क्रीडन्ति, तथापि वयं वक्तुं शक्नुमः एव। तत्र नित्यबहुवचनान्तत्वं तु नास्ति एव। पुल्लिङ्गे वा नपुंसके वा प्रयोगः अस्ति एव। एतदुभयमपि अस्माभिः स्मर्तव्यम्। अनन्तरमस्ति समाः इति शब्दः। गतासु समासु सः प्रगतिम् असाधयत्। कश्चन प्रगतिं प्राप्स्यामि इति सङ्कल्पं कृतवान्, प्रयत्नमपि कृतवान्। वर्षाणि गतानि, वर्षेषु गच्छत्सु सः प्रगतिं प्राप्तवान् इत्येव एवं कथ्यते।
गतासु समासु सः प्रगतिम् असाधयत्। अत्र समाशब्दः स्त्रीलिङ्गः बहुवचनान्तः च प्रायः। अमरकारः वदति अस्त्री शरत्समाः इति। तस्य सुधाव्याख्याने एवं लिख्यते बहुवचननिर्देशात् प्रायेण अयं बहुवचनान्तः इति ध्वनयति। क्वचित् वचनान्तरमपि अस्ति। समां समां विजायते इति सूत्रात् समायां समायाम् इति तत्र भाष्याच्च इति। अतः एकवचनान्तप्रयोगः अपि न दुष्यति, बहुवचनान्तप्रयोगोऽपि शिष्टसम्मतः एव। अतः वयम् एकवचनान्तप्रयोगमपि कर्तुं शक्नुमः, बहुवचनप्रयोगमपि कर्तुं शक्नुमः। मानिषाध प्रतिष्ठां त्वम् अगमः शाश्वतीः समाः यत्क्रौञ्च मिथुनादेकम् अवधीः काममोहितम् इति महर्षेः वाल्मीकेः शापवचनं यदस्ति तत्र एतस्य शब्दस्य एव प्रयोगः अस्ति। त्वं शाश्वतीः समाः प्रतिष्ठां मा अगमः। बहूनि वर्षाणि यावत् भवान् प्रतिष्ठां मा प्राप्नोतु। तस्मिन् अर्थे समाशब्दस्य प्रयोगः तत्र कृतः अस्ति। अग्रिमः शब्दः अस्ति जलौकाः। जलौकसः दृष्ट्वा बालाः भीताः। जलौकशब्दः सकारान्तः। जलौकाः जलौकसौ जलौकसः इति रूपाणि। सः नित्यबहुवचनान्तः। इत्युक्ते जलौकसं दृष्ट्वा बालाः भीताः इति प्रयोगः न करणीयः। जलौकसः दृष्ट्वा बालाः भीताः। अमरः स्त्रियां भूम्नि जलौकसः इति। जलौका इति आकारान्तोऽपि अस्ति एतस्मिन्नेव अर्थे। सः सर्ववचनान्तः, एकवचनेपि प्रयोक्तुं शक्यते एव। अतः आयुर्वेदे जलौका चिकित्सा इत्येव काचित् चिकित्सा अस्ति, यत्र एतेषां जलौकानां द्वारा रक्तस्य स्रावणं कार्यते। सा चिकित्सा उच्यते जलौका चिकित्सा इति। तत्र तु आकारान्त स्त्रीलिङ्गशब्दः एव स्वीकृतः अस्ति। तस्मात् कारणात् आकारान्तशब्दोऽपि अस्ति। वयं तस्य एव प्रयोगं कर्तुं शक्नुयाम, किन्तु ज्ञातव्यं सकारान्तशब्दोऽपि अस्ति इति। अनन्तरमस्ति पांसु शब्दः। पांसवः। पांसुभिः आकीर्णः अस्ति मार्गः इति वाक्यम्। पांसवः नाम धूलयः। पांसुः पांसू पांसवः। पांसवः नाम धूलयः। पांसु शब्दः पुंसि गुरुः गुरु गुरवः इव पांसुः पांसू पांसवः। प्रायः सः बहुवचनान्तः। पांसवः कस्मात् पादैः सूयन्ते पन्नाः शेरते इति निरुक्ते निर्वचनं दर्शितमस्ति। निरुक्तग्रन्थे पांसु शब्दस्य निर्वचनावसरे एतस्य वाक्यस्य प्रयोगः कृतः अस्ति। कथमपि भवतु नाम पांसु शब्दः पुल्लिङ्गः प्रायः बहुवचने प्रयुज्यते। प्रायः इत्युक्तमस्ति, तस्मात् कारणात् कदाचित् पांसुः मम पादे पांसुः लग्नः इति कश्चन कथयति चेत् दुष्टः प्रयोगः इति वक्तुं न शक्नुयाम। किन्तु पांसवः लग्नाः इति बहुवचनप्रयोगः उचितः, योग्यः। अग्रिमः शब्दः अस्ति सक्तवः। अत्रैव
अद्यतनकक्ष्यां समापयामः। अग्रिमकक्षायां पुनः मिलामः। नमो नमः।